Chapter 11, Sloka 32. Shri Bhagavan Uvacha. Shri Bhagavan Uvacha. Shri Bhagavan Uvacha. Kalosmi lokakshayakrit pravrittah. Kalosmi lokakshayakrit pravrittah. Kalosmi lokakshayakrit pravrittah. Lokan samahartumiha pravrittah. लोका समाहर्तुमिह प्रवृत्तः लोकान् समाहर्तुमिह प्रवृत्तः श्री भगवान् उवाच कालोऽस्मि लोकक्षयकृत् प्रवृत्तः लोकान् समाहर्तुमिह प्रवृत्तः श्री भगवान् उवाच कालोऽस्मि लोकक्षयकृत् प्रवृत्तः लोकान् समाहर्तुमिह प्रवृत्तः श्री भगवान् उवाच कालोऽस्मि लोकक्षयकृत् प्रवृत्तः लोकान् समाहर्तुमिह प्रवृत्तः श्री भगवान् उवाच कालोऽस्मि लोकक्षयकृत् प्रवृत्तः लोकान् समाहर्तुमिह प्रवृत्तः श्री भगवान् उवाच कालोऽस्मि लोकक्षयकृत् प्रवृत्तः लोकान् समाहर्तुमिह प्रवृत्तः ऋतेऽपि त्वान्न भविष्यन्ति सर्वे ऋतेऽपि त्वान्न भविष्यन्ति सर्वे ऋतेऽपि त्वान्न भविष्यन्ति सर्वे येव स्थिताः प्रत्यनीकेषु योधाः येव स्थिताः प्रत्यनीकेषु योधाः येव स्थिताः प्रत्यनीकेषु योधाः ऋतेऽपि त्वान्न भविष्यन्ति सर्वे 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 येव स्थिताः प्रत्यनीकेषु योधाः श्री भगवान् उवाच कालोऽस्मि लोकक्षयकृत् प्रवृत्तः लोकान् समाहर्तुमिह प्रवृत्तः ऋतेऽपि त्वान्न भविष्यन्ति सर्वे येव स्थिताः प्रत्यनीकेषु योधाः. Please like and share this video because you could be instrumental in helping someone around the world recite the Srimad Bhagavad Gita, thereby helping them to have a life of unending opulence, victory and prosperity. This is mentioned in chapter 18, Sloka 78. Yes, don't forget to buy my book, Leadership Can Be Child's Play. Namaste.